सरस्वती अष्टोत्तरशतनामावली ॐ श्रीसरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्तृकायै नमः ॐ शिवानुजायै नमः ॐ पुस्तकहस्ताय नमः ॐ ज्ञानमुद्रायै नमः ॐ रमायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापातकनाशिन्यै नमः ॐ महाश्रयायै नमः ॐ मालिन्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्सहायै नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ सीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ महाकलायै नमः ॐ सात्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ भावायै नमः ॐ गोमत्यै नमः ॐ जटिलायै नमः ॐ विन्ध्यवासाय नमः ॐ चण्डिकायै नमः ॐ सुभत्राय नमः ॐ सुरपूजितायै नमः ॐ विनित्रायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्मज्ञानैकसाधनायै नमः ॐ सौदामिन्यै नमः ॐ सुधामूर्तये नमः ॐ सुहीणाय नमः ॐ सुवासिन्यै नमः ॐ विद्यारूपायै नमः ॐ ब्रह्मजायायै नमः ॐ विशालायै नमः ॐ पद्मलोचनायै नमः ॐ शुम्भासुरप्रमथिन्यै नमः ॐ धूम्रलोचनमर्दिन्यै नमः ॐ सर्वात्मिकायै नमः ॐ त्रयीमूर्त्यै नमः ॐ शुभदायै नमः ॐ शास्त्ररूपिण्यै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः

ॐ वाग्देव्यै नमः ॐ वा राह्यै नमहम् ॐ वा रिजासनायै नमहम् ॐ चित्राम्बरायै नमः ॐ चित्रगन्धायै नमः ॐ चित्रमाल्यविभूषितायै नमहम् ऊङ्कान्तायै नमहम् ॐ कामप्रदायै नमः ॐ वोङ्ग्यायै नमः ॐ रूपसौभाग्यदायिन्यै नमः ॐ श्वेताननायै नमः ॐ रक्तमध्यायै नमः ॐ द्विभुजायै नमः ॐ सुरपूजितायै नमः ॐ निरञ्जनाय नमः ॐ नीलजङ्घायै नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुराननसाम्राज्यै नमः ॐ ब्रह्म विष्णु शिवात्मिकायै नमः ॐ हंसासनायै नमः ॐ महाविद्यायै नमः ॐ मन्त्रविद्यायै नमः ॐ सरस्वत्यै नमः ॐ महासरस्वत्यै नमः ॐ विद्यायै नमः ॐ ज्ञानैकतत्परायै नमः इति श्रीसरस्वत्यष्टोत्तरशतनामावलि समाप्ता